ॐ श्री परमात्मने नमः श्रीमद्भगवद्गीता अ तत्र दीयोऽध्यायः अर्जुनमुवाच जायसि चेत्कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरीमान् नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयशिवमे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नग ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत् कार्यते ह्यवशक् कर्म कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस उच्यते यस्तिन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियकर्मयोगम् असक्तस्य विशिष्यते नियतं कुरु कर्मत्वं कर्मजायो ह्यकर्मणः शरीरयात्रापि च तेन प्रसिद्धेदकर्मणः यज्ञार्थात् लोकोयन यन् तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर स यज्ञ पुरोवाच प्रजापतिः अनेन प्रसविश्वं यशवोस्तिष्ठकामधु देवान् भावयतानेन ते देवा भावयन्तु वः परस्परम् भावयन्तश्रेयः परमवाप्सथ इष्टान् भोगान्नि ओ देवा दास्यन्ति यज्ञभाविताः तैर्दत्तान्प्रदायोभ्यो यो, यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल् विषैः भुञ्जते ते पापा ये अन्नाद्भवन्ति भूतानि पर्जन्यादन्न सम्भवाः यज्ञाद् भवति पर्जन्य यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रन् नानुवर्तयतिह यः आघायुरिन्द्रियारामो मोघं पार्थ स जीवति यस्त्वात् त्मरतिरेव स्यात् आत्मतृप्तश्च मानुवः आत्मनेव च तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो नार्थो न ना कश्चन न चास्य सर्वभूतेषु कश्चिदर्थ व्यपाश्रय तस्मादसक्त सतत कार्यं कर्म समाचर असक्तो हाचर कर्म परमाप्नोति पुरुष कर्म नैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठस्तत्तदेवेतरजनाः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानुवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि हेहन्न वर्तेयन् जातु कर्मण्यतन्त्रितः मम वर्त्मानुवर्तन्ते मनुष्याप् पार्थसर्वशः उत्सिदेयुर्मे लोका न कुर्यां कर्म चेदहम् शङ्करस्य च कर्तासाम् उपहन्यामिमा प्रजाः सत्ता कर्मण्यविद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा सत्तश्चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदम् जनयेत् अज्ञानां कर्मसङ्गीनाम् जोषयेत् सर्वकर्माणि विद्वानुक्तः समाचरन् प्रकृतेः क्रियमाणानि

सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णभिन्न विचालयेत् मयि सर्वाणि कर्माणि संन्यश्चाध्यात्मचेत् निराशिर्निर्ममो भूत्वा युध्यस्वविगतज्वराः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न श्रूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसुव्यन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् सदृशं चेष्टते स्वस्या प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियश्चेन्द्रियश्चार्थे रागद्वेष व्यवस्थितौ तयोर्नवशमागच्छत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुण परधर्मास्त्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावह अर्जुन वाच अथ केन प्रयुक्तोऽयं पापञ्चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच कामयेश क्रोधयेश रजोद्गुणसमुद्भवः महाशनो महापाप्मा विद्येन मिहवैरिणम् व्रियते वनिर् यथा दर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनोबुद्धिर् अशाधिष्ठानमुच्यते यतैर्विमोह यत्तेष ज्ञानमावृत्य देहिनम् तस्मात् त्वेमिन्द्रियान्याद्यो नियम्येन भरतर्षव पाप्मानम् प्रजहि ज्ञानविज्ञानुनाशुणम् इन्द्रियाणि पराण्याहुर् इन्द्रियभ्यः परं मनः मनसस्तु परा बुद्धिर् यो बुद्ध्य परतस्तु सः एवं बुद्ध्य परं बुद्ध्वा संस्थाभ्यात्मानुमात्मना जहेशत्रुं महाबाहो कामरूपं दुरासदम् हरि ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषस्तु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम प्रत्युद्डायो ओम श्री कृष्णार्पणमस्तु ओम श्री कृष्ण